हन्तुं मदों कैटभम्। अक्षस्रपरशुङ्गवेषु कुलना पद्मं धनो सुन्दिका दण्डां शक्तिमसिं च चर्म जलजां घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददति हस्तैः सानाननां सेवेशैरिवमग्निमिह लक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनो सायकां हस्ताब्जैरदजलिन्दनन्तविलस शीतं सुतोर्याप्रभा गौरी देहसमुद्भवं त्रिजगता माधारभूतां पूर्वामन्त्र सरस्वती मनुभजे शुम्भालिलेव्याधिनी दामसमं प्रभां मृगपते स्कन्धैर्लां वेषणां कन्याभिकरवालखेटविलसत् हस्ताभिलासेवितां हस्तैश्चाक्रगदासिखेटविशिखा चापं गुणां तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे।